अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। झारखण्डराज्ये 43 विधानसभासनेषु प्रथमचरणस्य मतदानम् अद्य। 10 राज्यानाम् 31 विधानसभासनानि समेत्य वायनाड संसदीयासनाय अपि उपनिर्वाचनानि अद्यैव। प्रधानमन्त्री नरेन्द्र मोदी अद्य दरभंगा जनपदे प्रायः 12,000 कोटि मितराशेः विकासपरियोजनानां कुर्यात् शुभारम्भम्। मिथिलाञ्चल सीमाञ्चलाभ्यां भवेत् लाभः। झारखण्डराज्यस्य सारठ गोड्डा क्षेत्रयोः प्रधानमन्त्री नरेन्द्र मोदी कुर्यात् द्वितीयचरणार्थं निर्वाचनप्रचारम्। तत्रैव महाराष्ट्रे अमित शाहः कुर्यात् प्रचारम्। जेएमएम कांग्रेस दले समेत्य अन्यदलानि अपि प्रचारे संलग्नानि सन्ति। बुलडोजर एक्शन इत्येतस्मिन् कार्याचरणे शीर्षन्यायालये अद्य निश्चिता भवेत् दिङ्निर्देशावली। दण्डप्रदाने बुलडोजर इत्यस्य प्रयोगस्य पक्षे नास्ति न्यायालयः। गतरात्रौ भारतम् आगतवान् सऊदी अरेबिया देशस्य विदेशमन्त्री डॉक्टर एस जयशंकरेण सह मेलनं स्यात्। द्विपक्षीय सम्बन्धेषु भवेत् चर्चा। वार्ताः विस्तरेण। अद्य मिथिलाञ्चल सीमाञ्चलयोः कृते विशिष्टं दिनमस्ति। वस्तुतः प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहारराज्यस्य दरभंगा इत्यत्र प्रायः 12,000 कोटि रूप्यकात्मिकीं विकासपरियोजनानां शुभारम्भं कुर्यात्। एतदन्तर्गतं दरभंगा इत्यत्र एम्स संस्थानस्य निर्माणार्थं भूमिपूजनं भवेत्। सहैव मार्ग रेल ऊर्जा क्षेत्राणां 25 विकासपरियोजनानां शुभारम्भः अपि अद्यैव भवेत्। सहैव प्रधानमन्त्री नरेन्द्र मोदी दरभंगा बाईपास इति रेलस्थानकस्य उद्घाटनमपि कुर्यात्। एताभिः परियोजनाभिः मिथिलाञ्चल सीमाञ्चलयोः मिथः सम्पर्कः सुविधान्वितः भवेत् इति कथ्यमानमस्ति। महाराष्ट्र विधानसभा निर्वाचनम् आलक्ष्य राजनीतिपरः संघर्षः दृश्यमानः अस्ति। सर्वाणि अपि राजनीतिकदलानि यथायथं प्रचाराभियाने संलग्नानि सन्ति। एतस्मिन्नेव क्रमे प्रधानमन्त्री नरेन्द्र मोदी गतदिने महाराष्ट्रराज्यस्य चिमूर, शोलापुर, पुणे इत्येतेषु स्थानेषु निर्वाचनप्रचारयात्राः सम्बोधितवान्। सोलापुर स्थले निर्वाचनप्रचारयात्रायाः अवधौ असौ उक्तवान् यत् कांग्रेस दलं देशस्य निर्बलवर्गीयानां जनानां संविधानप्रदत्तान् अधिकारान् अपहर्तुं यतते। सहैव कांग्रेस दलम् आरक्षणविरोधी अस्ति इत्यपि असौ आक्षिप्तवान्। कांग्रेस देश के गरीबों, वंचितों को संविधान से मिले अधिकारों को खत्म करना चाहती है और शहजादे तो विदेश में जाकर खुलेआम आरक्षण खत्म करने की बात कह आए हैं। आरक्षण खत्म करने की कांग्रेस की इच्छा ये नई नहीं है। एससी, एसटी, ओबीसी के खिलाफ कांग्रेस कैसी भाषा का इस्तेमाल करती है। अब आज जब दलित, हमारे ओबीसी, हमारे आदिवासी एकजुट हो रहे हैं तो ये कांग्रेस वाले सबसे ज्यादा परेशान है। अगले 5 साल तक प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् महाराष्ट्र राज्ये महायुति प्रशासनम् एव राज्याय स्थिर प्रशासनं दातुं शक्नुयात् इति। प्रधानमन्त्री नरेन्द्र मोदी प्रवर्तमानमासस्य 16 दिनाङ्कतः 21 दिनाङ्कं यावत् देशत्रयस्य यात्रायै गमिष्यति। अत्रान्तरे असौ नाइजीरिया, ब्राजील, गुयाना इति देशानां यात्रां करिष्यति। अत्र क्रमे सर्वादौ प्रधानमन्त्री नरेन्द्र मोदी नाइजीरिया देशस्य राष्ट्रपतेः बोला अहमद तिनुबू इत्येतस्य निमन्त्रणं स्वीकृत्य नाइजीरिया देशे प्रवासं करिष्यति।
अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी भारत नाइजीरिया देशयोः मध्ये रणनीतिकसहभागितायाः समीक्षां समेत्य द्विपक्षीयसम्बन्धानां सुदृढीकरणम् उद्दिश्य चर्चां करिष्यति। ततः परं प्रधानमन्त्री नरेन्द्र मोदी ब्राजील देशे आयोजयिष्यमाणे G20 शिखरसम्मेलने सहभागितां कर्तुं रियो डी जेनेरियो इति नगरस्य यात्रां करिष्यति। एतदतिरिच्य प्रधानमन्त्री मोदी गुयाना देशस्य राष्ट्रपतेः डॉक्टर मोहम्मद इरफान अली इत्येतस्य निमन्त्रणे गुयाना देशस्य राजकीययात्रायां भविष्यति। निजयात्रावधौ प्रधानमन्त्री मोदी गुयाना देशस्य संसद् अपि सम्बोधयिष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः केन्द्रशासितप्रदेशस्य दादर नागर हवेली दमन दीव इत्येतस्य यात्रायां गता अस्ति। तावत् राष्ट्रपतिः अद्य सिल्वासा स्थिते नमो मेडिकल एजुकेशन एंड रिसर्च इंस्टीट्यूट इत्येतस्य संस्थानस्य यात्रां कुर्यात् अथ विभिन्नानां शैक्षणिकसंस्थानां छात्रैः शिक्षकैः समं संवादं कुर्यात्। ततः अनन्तरं राष्ट्रपतिः झण्डा चौक इति विद्यालयस्य उद्घाटनं समाचर्य सिल्वासा स्थले एव आयोज्यमानम् एकं सार्वजनिकं समारोहं सम्बोधयेत्। तावत् अद्रैव राष्ट्रपतिः सायं INS इति खुखरी स्मारकमपि गच्छेत्। केन्द्रशासितप्रदेशस्य दादरा नगर हवेली दमन दीव इत्येतस्य यात्रायां गतायाः राष्ट्रपतिवर्यायाः प्रदेशप्रशासकः प्रफुल्ल पटेलः स्वागतं कृतवान्। केन्द्रशासितप्रदेशस्य प्रथमे यात्राक्रमे प्राप्तायै राष्ट्रपतिवर्यायै सैनिकसम्मानं प्रदत्तं गतम्। अत्रान्तरे राष्ट्रपतिवर्या पक्षीगृहस्य अभियान्त्रिकी महाविद्यालयस्य अथ राष्ट्रिय फैशन औद्योगिकीति संस्थानपरिसरस्य यात्रां कृतवती। मध्यप्रदेशस्य उज्जैन नगरे 7 दिवसीयं 66तमम् अखिल भारतीय कालिदास समारोहम् उपराष्ट्रपतिः जगदीप धनखड़ मुख्यातिथिरूपेण सहभागितां गृहीतवान्। एतस्मिन् अवसरे उपराष्ट्रपतिः कलाक्षेत्रेण सम्बद्धानां बहूनां कलाकाराणां सम्मानं कृतवान्। कार्यक्रमं सम्बोधयन् उपराष्ट्रपतिः जगदीप धनखड़ कवेः कालिदासस्य साहित्यिकरचनाः चर्चितवान्। तेन उक्तं यत् महाकवि कालिदासस्य रचनासु मानवीयभावानाम् अद्भुतः सङ्गमः अस्ति। अस्माकं सर्वेषां कृते एतत् प्रेरणास्रोतत्वेन अस्ति। एतस्मिन् अवसरे मुख्यमन्त्री डॉक्टर मोहन यादवः, संस्कृति पर्यटन धार्मिक न्यास राज्यमंत्री धर्मेन्द्र सिंह लोधी, कौशल विकास रोजगार राज्यमंत्री उज्जैन जनपदस्य प्रभारी मंत्री च गौतम टीटवालः अपि उपस्थिताः आसन्। झारखंड विधानसभा निर्वाचनस्य प्रथमे चरणे अद्य राज्यस्य 43 विधानसभासनेषु मतदानं भवेत्। प्रथमे चरणे तत्र 83,600 प्रत्याशिनां भाग्यनिर्णयः भवेत्। एतेषु पूर्वमुख्यमन्त्रिणः चम्पई सोरेन इत्यस्य सरायकेला विधानसभासनमपि सम्मिलितम् अस्ति। प्रातः 7 सायं 5 यावत् राज्यस्य 43 आसनेषु प्रथमचरणपरं मतदानं भवेत्। राज्यस्य मुख्य निर्वाचनाधिकारी रविकुमारः संसूचितवान् यत् 950 मतदानकेन्द्रेषु सायं 4 यावत् मतदानं भवेत्। ये च खलु मतदानपङ्क्तौ यथाकालं स्थिताः भवेयुः ते मतदानं कर्तुं प्रभवेयुः। झारखंड राज्ये विधानसभायाः प्रथमचरणेन सममेव 10 राज्येषु व्यापृतेभ्यः 31 विधानसभायाः अथ केरल राज्यस्य वायनाड लोकसभायाः आसनेभ्यः अपि अद्य उपनिर्वाचनाय मतदानम् अनुष्ठितं स्यात्। एतेषु 31 विधानसभासनेषु असम, बिहार, छत्तीसगढ़, गुजरात, कर्णाटक, केरल, मध्यप्रदेश, मेघालय, राजस्थान, पश्चिम बंगाल राज्यानि समाहितानि सन्ति। निर्वाचनायोगस्य निर्देशानुसारं प्रातः 7 मतदानं समारब्धं स्यात्। शीर्षन्यायालये देशे बुलडोजर एक्शन इत्येतस्मिन् कार्याचरणम् आलक्ष्य अद्य दिग्निर्देशावली निश्चिता भवेत्। न्यायालयः दण्डप्रदाने बुलडोजर इत्यस्य प्रयोगस्य पक्षे नास्ति। आरोपिणः परिवारजनाः निर्दोषाः सन्ति, अतः भवनध्वंसनम् अनुचितम् अस्ति।
झारखण्ड महाराष्ट्र विधानसभा निर्वाचनम् आलक्ष्य भाजपादलस्य दिग्गजाः नेतारः सजवं प्रचारं समाचरन्ति। अत्र क्रमे केन्द्रीयः गृहमन्त्री अमितशाहः अद्य महाराष्ट्रस्य यात्रां कुर्यात्, अथ दादासाहब साबल नॉलेज सिटी दोडाईचा इत्यत्र जनसभां सम्बोधयेत्। तावत् मध्याह्ने केन्द्रीयगृहमन्त्री चालीसगांव इत्यत्र स्थिते छत्रपति शिवाजी महाराज इति प्राङ्गणे जनसभां कुर्यात्। ध्येयं यत् महाराष्ट्रे नवम्बर मासस्य 20 दिनाङ्के मतदानम् अनुष्ठास्यते। ह्यः कार्तिकमासस्य शुक्लपक्षस्य एकादशी आसीत्। देवोत्थानैकादशी नाम्ना एषा तिथिः अत्यन्तं पुण्या मन्यते। देवोत्थानैकादश्यां पुण्यस्नानाय अतिमात्रं श्रद्धालवः अयोध्यानगर्याः सरयूतटे दृष्टिं गताः। श्रीविश्वनाथनगर्यां काश्यामपि श्रद्धालवः एतस्मिन् पावनावसरे पुण्यावगाहनं कृतवन्तः। देवोत्थानैकादश्यां भगवान् विष्णुः चतुर्मासानन्तरं जागर्ति इति विशेषः। देशस्य अनेकेषु भागेषु देवोत्थानैकादश्यां तुलसीविवाहः अपि पर्वरूपेण आचर्यते। एतस्यां तिथौ शालिग्रामस्वरूपस्य भगवतः विष्णोः विवाहः तुलसीदेव्या सह भवति। अवधेयं यत् तुलसीदलं सनातनधर्मणि अत्यन्तं पवित्रं मन्यते। एतच्च माङ्गलिककार्येषु शुभारम्भस्य प्रतीकभूतं भवति। एतस्मिन् अवधौ तीर्थेषु पुण्यावगाहनं भवति, विशिष्टमिति तु विदितमेव। अग्रिमवर्षे आयोजयिष्यमाणस्य नेत्रकुम्भस्य सफलायोजनम् उद्दिश्य दिल्लीस्थिते अम्बेडकर इंटरनेशनल सेंटर इति केन्द्रे एकः कार्यक्रमः आयोजितः गतः। अत्र कार्यक्रमे देशस्य विभिन्नभागेभ्यः समागताः स्वयंसेवकाः, सेवाप्रदानसंस्थानां प्रतिनिधयः, प्रभूतसंख्यायां चिकित्सकाः अथ समाजसेवाव्रतिनः सम्मिलिताः अभवन्। सऊदी अरेबिया देशस्य विदेशमन्त्री प्रिंस फैसल बिन फरहान इत्येषः 2 दिवसीयस्य आधिकारिकयात्रायै भारतं प्राप्तवान्। अथ प्रथमदिवसे तस्य मेलनं विदेशमन्त्रिणा डॉ एस जयशंकरेण सह भवेत्। अवधेयं यत् तस्य इयं यात्रा बहुपक्षीय भारत सऊदी अरेबिया द्विपक्षीयसम्बन्धेषु गतिं प्रदास्यति। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।